ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्मविद्याचार्याय नचिकेतसे च। भाष्यं पठ्यते। अहं पठामि। आमाम्। अनाद्य अविद्या प्रसुप्ता उत्तिष्ठ हे जन्तव आत्मज्ञानाभिमुखा भवत जागृता ज्ञाननिद्राया घोररूपायाः आरम्भतः सर्वान् आरम्भतः एतस्य श्लोकं पठामि। एतस्य मन्त्रस्य आरम्भभाष्यम्। एवं पुरुषः। आम्। एवं पुरुष आत्मनि सर्वं प्रविलाप्य नामरूपक नामरूपकर्मत्रयम् यन्मिथ्या विजृंभितं क्रियाकारकफललक्षणं स्वात्मयाथात्म्यज्ञानेन मरि मरीच्युदक रज्जुसर्प गगनमलानिभ मरीचिरज्जु गगनस्वरूप दर्शनेन इव स्वसः प्रशान्तात्मा कृतकृत्यो भवति यतो यतो तत्तस्त तद्दर्शनार्थम्। यतः अतः तद्दर्शनार्थम्। यतः अतः तद्दर्शनार्थम्। Correct. अनाद्य अविद्या प्रसुप्ता उत्तिष्ठ हे जन्तव आत्मज्ञानाभिमुखा भवत जाग्रत अज्ञान निद्राया घोररूपायाः सर्वानर्थ बीजभूतायाः क्षयं कुरुत। कथम्? पर्याप्तं। तावत् आहत्य श्रुतिः एतावता केन प्रकारेण आत्मनः चिन्तनं करणीयम्
अधिष्ठान चैतन्यम यदस्ति तदेव आत्मा अस्ति तदेव अहमस्मि इति विचारस्य प्रक्रियां निर्दिश्य प्रविलापन क्रमेण आत्मविचारः करणीयः। आहत्य किं करणीयम् इति सर्वम् उक्त्वा किं निमित्तं करणीयम् इत्यप्यारम्भतः अत्र निर्दृश्यते। एतत् सर्वं ज्ञात्वा अस्माभिः सर्वैः अपि साधकैः जीवैः मनुष्यैः वा आत्मज्ञानाभिमुखता प्राप्तव्या भवति। एतन्निमित्तमेव प्रयत्नः करणीयः भवति। ज्ञात्वा अपि यदि प्रयत्नं न कुर्मः तदा अस्माकं जीवने आलस्यमस्ति। एतत् प्राप्तुम् अस्माकं मनसि प्रामुख्यं नास्ति, अपितु संसारे एव सुखमस्ति। संसारात् मुक्तिं न इच्छति। संसारः बन्धनमिव तस्य न प्रतिभाति इत्यर्थः। संसारः यदि बन्धनं प्रतीयते तर्हि बन्धनमोक्षाय प्रयत्नः क्रियते। संसारः यदि सुखरूपः प्रतीयते तर्हि किमर्थं सः तस्मात् बहिर्गन्तुं प्रयत्नं कुर्यात् इति स्पष्टमस्ति। परन्तु अज्ञानेन एव तथा अभिमुखता अस्ति संसारं प्रति इति वारं वारं निर्दिश्य माता श्रुतिः इदानीम् अस्मान् सर्वान् अपि पुत्रान् सम्यक्तया संबोधयन्ती अस्ति। किं वदन्ती अस्ति? हे जन्तवः, हे जीवाः, प्राणिनः सर्वे पुत्राः उत्तिष्ठत। उत्तिष्ठत अर्थात आत्मज्ञानाभिमुखाः भवत। आत्मज्ञानं प्रति अभिमुखता अर्थात आत्मज्ञान प्राप्तये आत्मज्ञानार्थम इदानीम् अस्माकम् अभिमुखता। अभिमुखता इत्युक्ते प्रामुख्यम्। अस्माकं प्रातः उत्थाय यदि 15 कार्याणि सन्ति तर्हि 15 कार्येषु प्रथमं यत् मुख्यं कार्यमस्ति तत् मुख्यं कार्यं प्रति यदा उच्यते तदा अभिमुखता। तत् कार्यं प्रति तन्निमित्तम् आभिमुख्यं भवति, तदेव अस्ति अभिमुखता। अतः अभिमुखता कस्मिन् कार्ये? आत्मज्ञान निमित्तम्, आत्मज्ञानार्थम्, आत्मज्ञानाय इत्युक्ते भवतूनां 100 कार्याणि स्युः परन्तु तेषु अपि 100 कार्येषु कुत्र प्रामुख्यमस्ति? प्रामुख्यमस्ति आत्मज्ञान प्राप्तये, आत्मज्ञानार्थम्। अतः आत्मचिन्तनाय, आत्मज्ञानाय, तद्ज्ञातुं यद्यद् आवश्यकमस्ति तत् करणीयमिति आग्रहपूर्वकं सूचयन्ती अस्ति श्रुतिः। आत्मज्ञानाभिमुखाः भवत इति। तदर्थं जाग्रत। जाग्रत इत्युक्ते जागृतः एव अस्ति। भवन्तः सर्वे इदानीं मां शृण्वन्ति चेत् किं सुप्ताः भवन्ति? नैव खलु। एवं श्रुतिः यदा वदति, माता यदा वदति, अरे पुत्र, अरे पुत्र, पुत्रः शृण्वन्नेव अस्ति, शृणोति एव, परन्तु सा जागृतिः कीदृशी जागृतिः अस्ति? सा जागृतिः शृण्वन् अपि इदानीं पुनः जागृतः भवतु इति सूच्यते। तर्हि तस्य तात्पर्यमस्ति अवधानं करोतु, तद्विषये सावधानः भवतु, दत्तचित्तः भवतु इत्यर्थः। किमर्थम्? यतोहि यथा निद्रायां
किमपि न अवबुध्यते तथैव अज्ञान कारणात् यद्यपि व्यवहारः क्रियते तथापि अहं कः मम स्वरूपं किम् किमर्थम् अहम् एतत् तत् प्राप्तुं प्रयतनं करोमि मया प्रयत्नः क्रियते इति एतत् सर्वमपि किमर्थमस्ति स्वस्वरूप अनवबोध कारणात् अज्ञानात् इत्यर्थः अतः अज्ञानम् एव यथा रात्रौ सुषुप्तौ निद्रा न किमपि अवबुध्यते तथैव दिने जाग्रद अवस्थायामपि आत्मनः स्वरूप विषये किमपि न अवबुध्यते किंचिदपि न अवबुध्यते यस्य स्वरूपे रोदनं नास्ति सः रोदनं करोति चेत् सः स्वात्मानं न जानाति इत्यर्थः धनिकः कश्चन धनार्थं यदि सः भिक्षार्थं गच्छति तर्हि स्वात्मनः धन विषये स्वात्मनः विषये स्वात्मानं सः न जानाति अहं कः इति तथैव जीवः स्वयं महाधनिकः अस्ति परंतु स्वधनं सः न जानाति तस्मात् इतस्ततः भ्रमति अटति तदर्थं प्रयत्नं करोति अतः एषा अवस्था एव उच्यते तस्य अज्ञान निद्रा अतः अज्ञान निद्रायाः एषा अज्ञान निद्रा पुनः कीदृशी अस्ति घोर रूपा अस्ति घोर रूपा इत्युक्ते सामान्य अज्ञान निद्रा चेत् सामान्य निद्रा चेत् कश्चन वदति चेत् श्रूयते घोर निद्रा चेत् वदति चेदपि न श्रूयते कदाचित् तस्य मुखे जलं क्षिप्यते तदा सः निद्रातः उत्थितः भवति तावती निद्रा भवति घोर निद्रा अथवा यस्यां निद्रायां घोरिका क्रियते सापि घोर निद्रा उच्यते गाढ़ निद्रा इति घोर निद्रा इत्युक्ते यस्यां निद्रायां स्वप्नाः अपि न सन्ति सा निद्रा यदि निद्रायां स्वप्नः अस्ति तर्हि सा निद्रा घोर निद्रा नास्ति गाढ़ निद्रा नास्ति अतः घोर निद्रा गाढ़ निद्रा इत्युक्ते स्वप्नाः अपि तस्यां निद्रायां न भवन्ति एतादृशी एषा निद्रा जाग्रद अवस्थायामपि स्वात्मनः विषये किंचिदपि यदा न अवबुध्यते यथा सर्पं दृष्ट्वा धावनं करोति चिन्तनस्यपि सामर्थ्यं तस्य न तिष्ठति तदानीं रज्जु विषये तस्य किंचित् ज्ञानम् अस्ति इति वक्तुं शक्यते नैव शक्यते यदि रज्जु विषये किंचित् ज्ञानम् अस्ति चेत् तस्य संशयः भवेत् एषः सर्पः वा रज्जुः वा इति परन्तु किंचिदपि ज्ञानं नास्ति तद्वत् स्वात्म विषये किंचिदपि तस्य चिन्तनं नास्ति बोधः नास्ति अतः एषा अज्ञान निद्रा कीदृशी अस्ति घोर रूपा अस्ति एषा घोर रूपा अज्ञान निद्रा सर्वानर्थ बीजभूता अस्ति सर्व अनर्थ अर्थात सर्व प्रकारकम अनर्थम यस्मात् उत्पद्यते यस्याः निद्रायाः यस्मात् अज्ञानात् अज्ञान निद्रायाः उत्पद्यते एषा यतो हि सर्वः अपि अनर्थः मनुष्यः दुःखं किमर्थं प्राप्नोति सुख स्वरूपः अस्ति तथापि सर्व सुख सागरः अस्ति तथापि किंचित सुखं प्राप्तुं किमर्थं धावनं करोति मनुष्यः मानवः सर्वः अपि जीवः ज्ञान स्वरूपः अस्ति तथापि किंचिदपि अथवा किंचिदेव जानाति अजः अस्ति तथापि सः
मम अमुक दिनांके अमुक समये जन्म इति चिन्तयति, अजः इति कारणात् षड्विकार रहितः अस्ति, तस्य मृत्युः नास्ति, तथापि मम मरणं भविष्यति, इदानीम् अहं मरणं प्राप्स्यामि। अनात्मभिः सह तस्य सङ्गः अपि नास्ति, तथापि देहधर्मान् अधिकृत्य सः अहं रुग्णः वा स्वस्थः वा इति चिन्तयति। एवम् एतादृशः जीवः, एतादृशः प्राणी एतस्य अनर्थस्य, यस्मिन् अनर्थे जीवति, अनर्थः इत्युक्ते संसारः एव अनर्थः अस्ति, यस्मिन् अनर्थे जीवति तस्य अनर्थस्य मूलं किमस्ति? स्वरूपस्य अज्ञानम्। अतः अनर्थः एषः सर्वानर्थरूपः, एतत् एषः यः अस्ति, एतद् यदज्ञानमस्ति तस्य अज्ञानस्य सर्वानर्थ बीजभूतायाः, बीजरूपम् अस्ति तस्मादेव उत्पद्यते, सर्वानर्थ बीजभूतायाः अज्ञाननिद्रायाः क्षयं कुरुत। जाग्रत एतस्य अर्थः सर्वानर्थ बीजभूतायाः अज्ञाननिद्रायाः घोररूपायाः अज्ञाननिद्रायाः क्षयं कुरुत। क्षयं कुरुत इत्युक्ते नाशं करोतु। कथं नाशः भविष्यति? रज्जुसर्पः, सर्पः दृश्यते, दण्डेन मारणं करोति चेत् सः सर्पः मरणं प्राप्नोति? नैव प्राप्नोति। एवमेव एषः संसारः, एतत् जगत् अस्ति, एतत् जगत् कथं नष्टं भविष्यति? अहं किमपि न करिष्यामि इति सङ्कल्पं करोति चेत् नष्टं भवति? नैव भवति। अहं यज्ञं करिष्यामि इति सङ्कल्पं करोति चेत् नष्टं भवति? नैव भवति। यज्ञस्य पुण्यं प्राप्य पुनः स्वर्गलोकं प्राप्स्यति, अन्यत् लोकं प्राप्स्यति। स्वर्गलोकः अपि जगदन्तर्गतमेव, संसारे एव वर्तते, संसारप्राप्तिः। किमपि न क्रियते चेदपि जगतः समाप्तिः नास्ति, यतोहि देहेन कर्म न क्रियते, परंतु मनसा क्रियते, बुद्ध्या क्रियते, वाचा क्रियते। गत जन्मनि कृतानि कर्माणि, जन्मसु जन्म जन्मांतरेषु कृतानि कर्माणि, तानि सर्वाणि एकत्रितानि। अतः संसारः एवं नष्टः न भवति। अद्य न क्रियते, श्वः क्रियते, बुभुक्षा भविष्यति, तदानीं कर्म क्रियते। कश्चन हिंसकः पशुः प्राणिः पुरतः आगच्छति, तदा क्रियते, आत्मरक्षणाय क्रियते अथवा पलायनं क्रियते। कर्माणि तु सन्ति। अतः कर्म त्यागेन संसार त्यागः भविष्यति इति नास्ति। परं कर्म करोति चेदपि, कर्म त्यागमपि करोति चेदपि योग्य अवगमन पूर्वकं, स्वरूप बोध स्वरूपावबोध पूर्वकं यदि कर्म त्यागं करोति तर्हि तस्य कर्मणः फलं प्राप्यते, इत्युक्ते त्यागफलं प्राप्यते। अन्यथा तस्य त्यागस्य न किमपि फलमस्ति। तथैव कर्माणि क्रियन्ते चेदपि योग्यावगमन पूर्वकं कर्माणि क्रियन्ते चेत् तानि कर्माणि पुनः बंधन रूपाणि न भविष्यन्ति। अतः ईशावास्योपनिषदि तदेव उक्तम्, कुर्वन्नेवेह कर्माणि इति भवद्भिः स्मर्यते। आहत्य एतेन ज्ञानेन अवगमनेन आत्मस्वरूपावबोधेन एतस्याः सर्वानर्थबीजभूतायाः अज्ञाननिद्रायाः नाशं कुरुत, क्षयं कुरुत इति। कथं क्षयं करणीयं, कः उपायः इति उपायमपि अत्र निर्दिशति। भाष्यं पश्यामः। कथं कथं प्राप्योपगम्य प्राप्योपगम्य वरान् प्रकृष्टान् आचार्यान्
परामर्शिष्टान् आचार्यान् तद्विदः तद्विदः तदुपदिष्टम् तदुपदिष्टम् सर्वान्तरम् आत्मानम् अहमस्मि इति निबोधत अवगच्छत। सर्वान्तरम् आत्मानम् अहम् अस्मि इति निबोधत अवगच्छत। न हि उपेक्षितव्यम् इति श्रुतिः न हि उपेक्षितव्यम् श्रुतिः श्रुतिः अनुकम्पया आह मातृवत् अनुकम्पया मातृवत् अतिसूक्ष्म बुद्धि विषयत्वात् ज्ञेयस्य सूक्ष्मबुद्धिविषयस्य किम् इव किमिव किमिव सूक्ष्म बुद्धिः इति उच्यते। सूक्ष्मबुद्धिः इति उच्यते। क्षुरस्य धारा अग्रम् पुरस्य धारा अग्रम् निशिता तीक्ष्णीकृता निशिता दुरत्यया दुःखेन स्याः सा दुरत्यया यथा सा पद्भ्यां दुर्गमनीया तथा दुर्गमनीया तथा दुर्गम दुस्सम्पाद्यम् इत्येतत्। दुर्गं पथः पन्थानं तत्त्वज्ञानलक्षणं मार्गम् कवयः मेधाविनः वदन्ति ज्ञेयस्य अतिसूक्ष्मत्वात् तद्विषयस्य ज्ञानमार्गस्य दुस्सम्पाद्यत्वं वदन्ति इति अभिप्रायः। अतः कथम एतस्याः घोररूपायाः सर्वानर्थबीजभूतायाः अज्ञाननिद्रायाः क्षयं कुरुत इति। कथं क्षयं कुरुत इति श्रुतिः स्वयमेव निर्दिशति। अतः तत् उच्यते प्राप्य प्राप्य वरान् निबोधत इति अस्ति खलु। प्राप्य प्राप्य इत्युक्ते उपगम्य। उपगम्य इत्युक्ते समीपं गत्वा। उप इति समीपं, समीपं गत्वा। कुत्र समीपं गत्वा, कस्य समीपं गत्वा इति निर्दिशति। वरान् समीपं गत्वा। वरान् इत्युक्ते वरः इत्युक्ते श्रेष्ठः पूज्यः। वरान् इत्युक्ते प्रकृष्टान्, तादृशान् प्रकृष्टान्। प्रकृष्टाः इत्युक्ते के? आचार्याः। आचार्यान् इत्युक्ते तादृशान् प्रकृष्टान् वरान् आचार्यान् उपगम्य। कीदृशाः प्रकृष्टाः ते आचार्याः? श्रोत्रिय ब्रह्मनिष्ठाः। ये साक्षात् अपरोक्षतया आत्मानं जानन्ति, स्वस्वरूपतया तेषां बोधः अस्ति। न केवलं जानन्ति, स्वस्य अनुभवस्य आधारेण आत्मनः याथात्म्यं बोधयितुमपि शक्नुवन्ति। शास्त्रदृष्ट्या तर्कादिकं सर्वम् आश्रित्य, न्यायमाश्रित्य
प्रमाण सहितं सम्यक्तया बोधयितुं शक्नुवन्ति तादृशाः ये आचार्याः सन्ति ये अस्माकं जिज्ञासा समाधानं कर्तुं समर्थाः तान् प्रकृष्टान् आचार्यान् इत्युक्ते ते कीदृशाः इति भाष्ये भगवान् शंकराचार्यः स्वयं वदति तद्विदः तद्विदः इत्युक्ते तत्तत्त्वं यदात्मतत्त्वमस्ति तदात्मतत्त्वं ते जानन्ति तत्त्वविदः तद्विदः ते ये तत्त्वविदः सन्ति तान् यान् ये जानन्ति तान् उपगम्य इत्यर्थः तत्त्वविदः तत्त्वविदः उपगम्य किं करणीयम् उपदिष्टं यदस्ति अर्थात तेषां समीपं गत्वा अस्माभिः यथा भगवद्गीतायाम् उच्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया अर्थात तेषां समीपं गत्वा चरणौ प्रणम्य प्रणामं कृत्वा साष्टांग निवेदनं कृत्वा किमर्थम् आगतः इति प्रयोजनम् उक्त्वा अनन्तरं स्वस्य आत्मसमर्पणम् इत्युक्ते यथा आचार्याः सूचयन्ति तदात्मतत्त्वविषये तथा तस्मिन् विषये विचारः करणीयः तत्र यदि किमपि न अवगतम् अथवा सन्देहः संशयः भवति तर्हि संशय निराकरणाय प्रश्नः करणीयः तदा ते तस्य प्रश्नस्य निराकरणमपि दास्यन्ति एवं एते ये तत्त्वज्ञानिनः सन्ति तत्त्वदर्शिनः सन्ति ते तद् उपदेक्ष्यन्ति तज्ज्ञानम् एते आत्मदर्शिनः तस्य ज्ञानस्य उपदेशं करिष्यन्ति इति यथा उच्यते इत्युक्ते अहंकारदृष्ट्या आत्मबोधः न शक्यते आत्मबोधः तदा एव शक्यते यदा अहं न जानामि इति संपूर्णतया अंगीक्रियते एकं द्वितीयं यः जानाति सः मत्तः वयसा यदि कनिष्ठः चेतपि सः जानाति इत्यपि अंगीक्रियते श्रद्धापूर्वकं भावपूर्वकं तदा एव संभवति अन्यथा न संभवति इति स्मरणीयम् अतः श्रद्धापूर्वकं भावपूर्वकं समर्प्य आत्मानं समर्प्य मनः बुद्धिः इत्यादिकं सर्वं समर्प्य पूर्ण मनसा तत्र सः सेवनीयः इति तदा सः उपदेशं करोति तेन तदुपदिष्टं तत् ब्रह्मज्ञानेन उपदिष्टं यत् ब्रह्मज्ञानम् अस्ति तेन किम् उपदिष्टं सर्वान्तरम् आत्मानम् अहमस्मि इति तस्य उपदेशद्वारा एतदवबुध्यते सर्वान्तरं सर्वेषु अन्तः विद्यते इति सर्वत्र विद्यते इति जड़चेतन पदार्थेषु सर्वत्र तदेव तदेकमेव चिद्घन परमात्मा अस्ति इति तदेकः एव इति एतद् यत् उपदिष्टं तेन आचार्येण तत् अहं तदेव सर्वान्तरम् अर्थात सर्वान्तरः आत्मा अहमस्मि इति उपदिष्टं सर्वान्तरम् आत्मानम् इत्युक्ते यः यस्य आत्मनः उपदेशः तेन विदुषा कृतः अहं तदेव अस्मि इति निबोधत इत्युक्ते अवगच्छत नि उपसर्गपूर्वकं बुधधातुः अस्ति निबोधत नितराम् अर्थात सम्यक्तया स्वस्वरूपम् अवगच्छत इत्यर्थः नहि उपेक्षितव्यमिति श्रुतेः तात्पर्यमस्ति श्रुतिः किं वदति यदि एवं प्रकारेण त्वया प्रयासः कृतः तादृशाः विद्वांसः त्वया लब्धाः तान् उपगम्य त्वया आत्मोपदेशः श्रुतः अवबुद्धश्च ज्ञातः ज्ञात्वा अवगम्य पुनः प्रमादः न करणीयः इत्युक्ते
तत्र आत्मसाक्षात्कार पर्यन्तं प्रयासः करणीयः इत्यर्थः। अतः एतदर्थं मंत्रे अग्रिमशब्दाः उच्यन्ते। क्षुरस्य धारा निशिता दुरत्यया दुर्गम पथस्तत् कवयो वदन्ति इति भाष्ये तदेव इदानीं बोधयति। न हि उपेक्षितव्यः उपेक्षितव्यमिति अर्थात् तद् यदात्मानम् अवबुद्धमात्मानं पुनः यः एषः आत्मा सः पुनः उपेक्षणीयः नास्ति, तस्य उपेक्षा करणीया नास्ति इति श्रुतिः अनुकंपया मातृवत् अनुकंपया आह। यथा माता पुत्रस्य उपरि पुत्र्याः उपरि अनुकंपां करोति दयां करोति वदति, तद्वत् श्रुतिः अपि अनुकंपां कृत्वा दयां करुणां कृत्वा करुणायाः प्रकटनं कृत्वा मातृवत् माता यथा वदति तद्वत् अनुकंपया श्रुतिः आह। किमर्थम्? अति सूक्ष्म बुद्धि विषयत्वात् ज्ञेयस्य। ज्ञेयम् इत्युक्ते ज्ञेयं ब्रह्म। यद् ज्ञातुं वयं तान् आचार्यान् उपगताः सः ते आचार्याः यं विषयम् उपदिशन्ति सः विषयः कः अस्ति? अस्माकं जिज्ञासा आत्मजिज्ञासा अस्ति, ब्रह्म जिज्ञासा अस्ति। अतः जिज्ञासायाः विषयः किं? ब्रह्म। कः विषयः अभवत्? ब्रह्म। अतः ज्ञेयस्य अर्थात् ब्रह्मणः विषयस्य सः विषयः कीदृशः अस्ति? अतिसूक्ष्म बुद्धि विषयः अस्ति। अतिसूक्ष्म बुद्धि विषयत्वात् यतोहि एवं नास्ति, एकवारम् उक्तं परमात्मा अस्ति इति। अस्ति, परमात्मा अस्ति इति सर्वे वदन्ति, सर्वे तावदपि वदन्ति। प्रतिकणं परमात्मा अस्ति, कणेषु सर्वत्र परमात्मा विद्यमानः अस्ति इत्यपि वदन्ति। परन्तु तत्रैव प्रतिकणम् उक्त्वापि तत्र आदरः नास्ति। सर्वेषु परमात्मा अस्ति इति उक्त्वा अपि आदरः नास्ति, अपमानं क्रियते। परमात्मा सर्वत्र अस्ति, सर्वदा अस्ति, सर्वपदार्थेषु अस्ति। अतः परमात्मा सर्वमपि पश्यति खलु। तथापि ते किं वदन्ति? यथा कोऽपि न पश्येत् न पश्यति तथा करोतु। कथं संभवति? चोरः चौर्यं करोति न कोऽपि पश्यति इति कथं संभवति? असत्यवादी असत्यं वदति न कोऽपि जानाति इति कथं शक्यते? इत्युक्ते परमात्मा सर्वत्र अस्ति इति वदन्नपि, इत्युक्ते वयम् एवं व्यवहरन्तः अपि वदन्तः अपि वस्तुतः परमात्मनः अवगणनामेव कुर्मः। अस्माकम् अवधानं तत्र न भवति। एतम् अंशम् अधिकृत्य श्रुतिः यत्र वदन्ति अस्ति, पश्यतु एवं प्रकारेण भवतः वेदान्त श्रवणं कार्याय न भविष्यति। वेदांत श्रवणं तु तदा एव कार्याय भविष्यति यदा सम्यक्तया तद् विषये आचरणं निरन्तरं जागरणं भवेत्, तदा एव सम्भवति। यतो हि एतत् कथमस्ति इति अतिसूक्ष्म बुद्धि विषयः अस्ति परमात्मा। सूक्ष्म बुद्धि विषयं ब्रह्म। अतिसूक्ष्म बुद्धि विषयत्वात् एवं सहजतया नावगम्यते। किमिव सूक्ष्म बुद्धिः? अर्थात सूक्ष्म बुद्धिः अस्ति इति परमात्मा चेत् किमिव कीदृशमिव? तस्य दृष्टान्तं किम्? अतः दृष्टान्तेन उच्यते क्षुरस्य धारा। क्षुरस्य धारा निशिता दुरत्यया इति पदं बोधयति। क्षुरस्य धारा। क्षुरः इत्युक्ते क्षुरिका, खड्गः। गुजराती भाषायाम् उच्यते खड्गस्य उपरि चलनमिव। बहवः खड्गं स्थापयित्वा तत्र नृत्यं कुर्वन्ति। तेषाम् अभ्यासः भवति, सर्वैः कर्तुं न शक्यते। अन्यथा
पादच्छिन्ना पादः छिन्नः भवति। एवं क्षुरस्य धारा, धारा इत्युक्ते अग्रभागः, अग्रम, निशिता, निशिता इत्युक्ते तीक्ष्णीकृता, अर्थात सम्यक् तत्र शार्पनेस आनीतमिति। एवं तीक्ष्णीकृता एषा या क्षुरस्य धारा अस्ति, तस्याः उपरि, धारायाः उपरि अत्ययं गमनं कथमस्ति? दुः, दुः इत्युक्ते दुष्करम्, अतः दुरत्यया, दुःखेन अत्यया, दुःखेन दुरत्यया इत्युक्ते दुःखेन अत्ययः यस्याः सा, दुरत्यया बहुव्रीहि समासेन, यस्याः अत्ययः अर्थात यस्याः यस्याः पारं गमनम् इति, पारगमनं कथमस्ति? दुरत्ययः अस्ति, दुःखेन अत्ययः, कष्टेन अत्ययः अस्ति, सा दुरत्यया इत्युक्ते यथा सा पदभ्याम दुर्गमनीया, पदभ्याम इत्युक्ते पादाभ्याम, चरणाभ्याम, पादद्वयेन यथा सा दुर्गमनीया अस्ति, अर्थात तस्याः उपरि गमनं दुष्करम् अस्ति, ते गन्तुं शक्नुवन्ति, येषाम् अभ्यासः अस्ति। यदि अस्माकम् अभ्यासः भवति तर्हि वयं गन्तुं शक्नुमः। अर्थात एतस्मिन् आत्मचिन्तने अपि एतदपि तथैव अस्ति, तद्वत् वर्तते। अतः यदि दुरभ्यासः इत्युक्ते अनात्मानं प्रति एव अस्माकं चिन्तनं चेत् दुरभ्यासः, अन्यथा सम्यक् अभ्यासः अस्ति चेत् अयमात्मा अवबोद्धुं न शक्यते इति नास्ति, शक्यते एव इति तात्पर्यमस्ति। अतः दुर्गमनीय, तथा दुर्गम, दुर्गम इत्युक्ते दुस्सम्पाद्यं, किं तत्? एतत् पथः, अयं मार्गः, अयं मार्गः इत्युक्ते आत्मावबोधमार्गः, आत्मानम् अवगन्तुम् अयं मार्गः दुर्गम, दुस्सम्पाद्यमस्ति इति। एतं मार्गं पन्थानं तत्त्वज्ञान लक्षणं मार्गमिति। अयं मार्गः इत्युक्ते किं स्वरूपः मार्गः? तत्त्वज्ञान स्वरूपः इत्युक्ते यत् एतस्मिन् मार्गे तत्त्वज्ञानं प्राप्यते इति, तत्त्वज्ञान रूपः अयं मार्गः अस्ति। एतं मार्गं किं वदन्ति? दुर्गं वदन्ति। के वदन्ति? कवयः। सूचयति, कवयः इत्युक्ते मेधाविनः, मेधाविनः वदन्ति, मेधाविनः वदन्ति, वदन्ति इत्युक्ते किं? वदन्ति इति पदस्य अर्थं बोधयति, ज्ञेयस्य अतिसूक्ष्मत्वात् तद्विषयस्य ज्ञानमार्गस्य दुस्सम्पाद्यत्वं वदन्ति इत्युक्ते अयं परमात्मा यः ज्ञेयविषयः इत्युक्ते इदानीम् अस्माकम् आत्मबोधस्य विषयः अस्ति, यम् आत्मानं ब्रह्म चैतन्यम् अवबोद्धुम् इदानीम् अहं प्रयत्नं कुर्वन्नस्मि, तत् एतत् न तथा स्थूलं, न तथा स्थूलम् इत्युक्ते यथा पूर्वं निर्दिष्टं सर्वभूत भौतिकं यदस्ति तत् स्थूलं मनः इत्यादिकं बुद्धिरित्यादिकमपि यद्यपि सूक्ष्मं तथापि स्थूलम् अवबोद्धुं शक्यते, इन्द्रियाणि देहः तत्सर्वं यथा अस्ति न तथा एतत्। अतः एतत्तु इतोपि सूक्ष्ममेव, अतः सुसूक्ष्ममिति उच्यते। एतं सूक्ष्मत्वात् विषयस्य ज्ञानमार्गस्य, अर्थात एतस्य विषयस्य, एतस्य ज्ञानमार्गस्य, आत्मावबोधमार्गस्य अर्थात आत्मनः अवबोधस्य इत्यर्थः दुस्सम्पाद्यम् अस्ति, न तथा सामान्यतया एतद् अवबोद्धुं शक्यते इति के वदन्ति? कवयः वदन्ति इति अभिप्रायः। अत्र अवधातव्यं किमस्ति? उत्तिष्ठत जाग्रत इति अवधातव्यं, यतोहि जगतः सर्वा आसक्तिः,
मोहमाया द्वन्द्वं सर्वमपि त्यक्त्वा परमात्मानं पश्य इति बोधयितुं प्रयासः अस्ति। सहजतया यदा यथा गृहे ज्येष्ठाः मातरः ज्येष्ठभ्रातरः भगिन्यः वदन्ति उत्तिष्ठत, किमर्थं विद्यालयगमनसमयः अभवत्, शीघ्रं सज्जो भव, वस्त्राणि धर, गृहाण एतत् इति सर्वं सूचयित्वा बालकाः सज्जीक्रियन्ते। तद्वत् अत्रापि उत्तिष्ठत जाग्रत इति नास्ति। अत्र उत्तिष्ठत जाग्रत इत्युक्ते सर्वं द्वन्द्वं मोहमाया रूपम् एतद् यत् जगत् अस्ति तत् सर्वं त्यक्त्वा पूर्णतः विहाय आत्मानं पश्य, परमात्मानं पश्य, अहं कः इति अवबोधत। तदर्थम् उच्यते जाग्रत इत्युक्ते स्वस्वरूपं पश्यत इत्युक्ते स्वस्वरूपे जागृतः भव इत्यर्थः। सामान्यतः यथा सर्वे योद्धारः युद्धं कर्तुम् उत्सुकाः आसन्, तथैव अर्जुनः अपि उत्सुकः आसीत् खलु महाभारते। परन्तु अयम् अर्जुनः महाभारते युद्धसमये अन्यस्य कस्यापि मनसि सः प्रश्नः न आगतः, न युधिष्ठिरस्य मनसि न च शत्रुपक्षे कस्यापि मनसि प्रश्नः आगतः। महान्तः बुद्धिमन्तः आसन् ते सर्वेपि, द्रोणाचार्यादयः पितामहादयः, परन्तु कस्यापि मनसि एवं संशयः एवं प्रश्नः न अभवत् यथा अर्जुनस्य मनसि अभवत्। अरे ते तु मम एव बान्धवाः सन्ति, सम्बन्धिनः सन्ति, एतेषां कृते एव आजीवनम् अस्माभिः कर्माणि क्रियन्ते, वयं धनमानयामः, व्यवस्थां कुर्मः, एतान् कथं मारयामः, एतान् मारयित्वा कथं जिजीविषामः, कथं जीवितुम् इच्छा कथं भवेत्, प्रतिफलं प्रतिपदम्। एवं अर्जुनः यत् वदति, अर्जुनस्य विषादः खलु, अर्जुनस्य अयं विषादः, अर्थात विषादं प्राप्य एव अर्जुनः परमात्मावबोधं कर्तुं समर्थः भवति। तस्य विषादः अपि परमात्म प्राप्ति निमित्तं साधनं भवति, उपायः भवति। अतः तस्य विषादः परमात्म प्राप्ति निमित्तम् उपायः भवति। एतस्मात् कारणादेव भगवान् वेदव्यासः प्रथम अध्यायस्य नाम अपि किं वदति, अर्जुन विषाद योगः, अर्थात अर्जुनस्य विषादः अपि योगः भवति। योगः इत्युक्ते परमात्मना सह युनक्ति योजयति इति योगः। विषादः अपि परमात्म प्राप्ति निमित्तं साधनं भवति। अत्र तादृश जागरणम् अस्ति। जागरणम् इत्युक्ते तथा जागरणं संसारस्य यदपि कष्टमस्ति, यदपि दुःखमस्ति, यदपि संसार विषये बन्धनमिव अनुभूयते, तत्सर्वम् अस्माकं योगः भवेत्। तादृशम् एव जागरणम् अत्र अपेक्षते। तथा जागृतिः अस्ति चेदेव परमात्म प्राप्तिः सम्भवति इति एतम् अंशमेव सूचयितुम् अत्र विशिष्य उक्तम्। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत इति। यदि किमपि कर्म अस्मान् ईश्वरं प्रति नयति तर्हि तत्कर्म योग संज्ञां प्राप्नोति। अतः यदि ईश्वर चिंतनं क्रियते, अध्यात्म चिंतनं क्रियते, तदा अध्यात्म चिंतनम् अध्यात्म योगः भवति। तदा एव अर्थात यतो हि ईश्वरं प्रति गन्तुम्, ईश्वरं प्राप्तुम् अयं मार्गः अस्ति। तस्मात् एव भगवद्गीतायाम् उक्तं स्वकर्मणा तमभ्यर्च्य सिद्धिं विन्दति मानवः इति। अस्तु, एतत् सर्वम् अस्ति इत्युक्ते इदानीम् अयं जीवः जागृतः, उत्तिष्ठः उत्थितवान् अस्ति।
तेन किं करणीयम्? अग्रे किं? तदर्थमेव श्रुतिः वदति प्राप्य वरान् निबोध, अर्थात श्रेष्ठ आचार्य अन्वेषणं करो। यह एतम इत्युक्ते अतिसूक्ष्म विषयं ब्रह्म चैतन्यं यदस्ति तत् बोधयितुं समर्थः यः अस्ति तस्य शरणं गच्छ। तत्र गत्वा स्वसंशय निराकरणं करोतु इत्यर्थः। एवं एतदेव पुनः तस्य शरणं गत्वा अवबुद्धं पठितं ज्ञातं उपनिषत् पाठित तेन आचार्येण, परन्तु अग्रे अपि किमपि कर्तुमस्ति वा नास्ति? अग्रे कर्तुमस्ति। किं? तत् सदा सर्वदा स्मरणीयं भविष्यति। भवन्तः ईशावास्योपनिषदि श्रुतवन्तः, ईशावास्यमिदगं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः। तेन त्यक्तेन भुञ्जीथाः इत्युक्ते किम्? तेन त्यक्तेन इत्युक्ते तद् यत् ईशावास्यमिति भावः कृतः तेन भावेन किं त्यक्तम् अभवत्? अनात्म भावः त्यक्तः अभवत्। यतो हि जगति यत्किमपि दृश्यते तत्सर्वं परमात्मा मात्रमेव अस्ति। परमात्मनः एव विलासः, परमात्मा एव तद्रूपेण प्रतीयते। एवं चेत् परमात्मा अस्ति। परमात्मा अस्ति इत्युक्ते परमात्मा अपि अस्ति, अनन्तरं पति पत्नी अपि अस्ति। परमात्मा अपि अस्ति, पुत्रः अपि अस्ति इति न। पुत्रः पुत्रवद् यद् दृश्यते तद् वस्तुतः परमात्मा एव अस्ति, न तु पुत्रः। पुत्रे पुत्रः परमात्मा पुत्ररूपेण आगतः इति दृष्टिः, तस्य अपेक्षा परमात्मा एव तद्रूपेण इत्युक्ते पुत्रः इति न परमात्मा एव इति। सर्वत्र परमात्मा भावः, परमात्मा दृष्टिः। जगति विद्यमानेषु सर्वेषु पदार्थेषु सह भावः यदा भवति, सा दृष्टि यदा भवति, इदानीम् एषः भावः प्राप्तः चेत् तस्य भावस्य रक्षणं करणीयं खलु। अन्यथा मासानन्तरम् ईशावास्यमिदं सर्वं विस्मर्यते, अनन्तरं पुनः कोशे स्थापनीयं सर्वमिति स्मर्यते, गृहे आवश्यकं सर्वमिति स्मर्यते, मम सुखार्थम् एतदिति स्मर्यते, अन्यस्य दुःखं भवतु वा कष्टं भवतु वा इति विस्मर्यते, केवलम् आत्मनः सुखमिति स्मर्यते, गच्छता कालेन तद् भवति। एवं भवति चेत् तत्सर्वं निरर्थकं भवति। अतः तदर्थम् उच्यते तद् यत् ज्ञातमस्ति, अर्थात् तद् पालयथ, तस्य रक्षणं कुर्वीत। तत् तेन त्यक्तेन भुञ्जीथाः। भुञ्जीथाः इत्युक्ते पालयेथाः, रक्षणं करणीयं। केन? तेन त्यक्तेन। यत् जगदात्मभावः त्यक्तः, इदानीम् आत्मस्वरूपभावे प्राप्तः अस्ति, तेन जगत् रूपेण जगदात्म रूपेण अनात्मानम् अधिकृत्य तद्रूपम् अधिकृत्य यदासीत् यस्य त्यागं कृत्वा इदानीम् आत्मा एव इति चिन्त्यते, तेन त्यक्तेन, अर्थात् आत्मभावेन आत्मनः रक्षणं करणीयम् इति उच्यते। एतदेव अत्र उपदेष्टुं श्रुतिः किं वदति? दुर्गम पथः इति। अयं मार्गः तथा सरलः नास्ति। कदाचित् आचार्यः प्राप्यते, उपदेशश्रवणं प्राप्यते, श्रुत्वापि बोधः अभवत् इति अबुध्यते। बहवः वदन्ति यद् ज्ञातव्यं तदहं ज्ञातवान् अस्मि, परन्तु संसारे एव पुनः रोदनं, पुनः जननं, पुनः मरणं, तत् तेषां समाप्तं न भवति। अतः जनन मरणं समाप्तं न समाप्तं चेत् अवबोधः जातः इति वक्तुं निरर्थकमेव। एतदर्थमेव श्रुतिः अत्र बहु विशेषतया आग्रहपूर्वकं वदति, प्राप्य वरान् निबोधत। अनन्तरं किमस्ति? अयं मार्गः निशिता दुरत्यया इव अस्ति। निशिता धारा, यथा क्षुरस्य धारा निशिता भवति, दुरत्यया भवति, तथा अयं मार्गः अस्ति। अतः अयं मार्गः इत्युक्ते दुर्गम पथः यदस्ति,
तत् कवयः इति क्रान्तदर्शिनः ऋषयः मुनयः एते सर्वे वदन्ति। अतः एकवारम् एतस्मिन् मार्गे आगतः अतः सम्यक् तस्मिन् मार्गे विचारं कुरु, प्रयत्नशीलः भव इत्यर्थः। अस्तु, इदानीं जिज्ञासा भवति अस्माकं मनसि, यत् प्राप्तुं श्रुतिः माता एवं साग्रहं वदन्ती अस्ति, तत् तस्य स्वरूपं किमस्ति? यत् प्राप्य मानवः मनुष्यः मृत्युमुखात् प्रमुच्यते इति, तत् इदानीं तस्य स्वरूपं श्रुतिः अग्रिममन्त्रद्वारा निर्दिशति। भाष्ये एकवारं संगतिं पश्यामः अग्रिममन्त्रस्य। तस्मात् पूर्वम् एकवारम् एतस्य मन्त्रस्य पुनः उच्चारणं कुर्मः। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधत, शूरस्य धारा निशिता दुरत्यया, दुर्गम पथस्तत्कवयो वदन्ति। भवतां कोऽपि प्रश्नः अस्ति वा तद्विषये? न चेत् अग्रे गच्छामः। नास्ति खलु? सम्यक्, भाष्यं पश्यामः। भाष्ये संगति अस्ति। तत्कथम् अतिसूक्ष्मत्वं ज्ञेयस्य इति उच्यते। स्थूलातावदियं मेदिनी, शब्दस्पर्शरूपरसगन्धोपचिता, सर्वेन्द्रिय विषयभूता, तथा शरीरम्। तत्र एकैक गुणापकर्षेण गन्धादीनां सूक्ष्मत्व महत्व विशुद्धत्व नित्यत्वादि तारतम्यम् दृष्टम् अबादिषु यावदाकाशम् इति, ते गन्धादयः सर्वे एव स्थूलत्वादि कारणाः। शब्दान्ताः यत्र न सन्ति, किमु तस्य सूक्ष्मत्वादि निरतिशयत्वं वक्तव्यम् इति। एतत् दर्शयति श्रुतिः। सूक्ष्मत्वादि निरतिशयत्वं किं वक्तव्यम्, अर्थात एतस्य परमात्मनः ब्रह्मचैतन्यस्य सूक्ष्मत्वादि निरतिशयत्वम्, अर्थात निरतिशयः आत्मा अस्ति, निरतिशयं ब्रह्म, सूक्ष्मत्वम् अर्थात सूक्ष्म स्वरूपं यदस्ति तत् एतद् विषये, एतस्मिन् विषये एतस्य सूक्ष्मत्वादिकं किमु वक्तव्यं। किमु वक्तव्यम् इत्युक्ते कैमुक्तिकन्यायेन वदति। किमर्थं? पूर्वदृष्टान्तं दर्शयति।
पूर्व दृष्टान्तं पश्यति चेत् अत्र दशम मंत्रः इन्द्रियेभ्यः परा ह्यर्थाः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेः आत्मा महान् परः। पुनः एकादशः मंत्रः महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषात् परं किंचित् सा काष्ठा सा परा गतिः। अत्र एकैकस्य परापरत्वमुक्तम् एकस्य अपेक्षया एकः कथं स्थूलः भवति इति। अधः क्रमेण यथा आकाशः आकाशः सूक्ष्मः ततः वायुः उत्पद्यते चेत् वायुः सूक्ष्मः यद्यपि परन्तु आकाश अपेक्षया स्थूलः। वायोः अग्निः उत्पद्यते अग्निः अपि सूक्ष्मः परं वायुरपेक्षया स्थूलः आकाशपेक्षया तु इतोपि स्थूलः। एवं अग्निद्वारा जलमुत्पन्नं जलम् अग्नि अपेक्षया इतोपि स्थूलम्। जलात् पृथ्वी उत्पद्यते पृथ्वी जलस्य अपेक्षया इतोपि स्थूलम् अर्थात स्थूला पृथ्वी ततः जलम यद्यपि स्थूलम परंतु पृथिव्याः अपेक्षया न्यूनमेव अस्ति किंचित् सूक्ष्मम्। एवं अधः क्रमेण पश्यामः चेत् स्थूलता क्रमात् दृश्यते उपरि क्रमेण पश्यामः चेत् सूक्ष्मता क्रमात् दृश्यते तदेव अस्ति स्थूलता सूक्ष्मता। ततः पुनः बुद्धिः अनन्तरं समष्टिबुद्धिः प्रकृतिः महत्तत्त्वम् इति सर्वं निर्दिश्य ततोपि अनन्तरं परमात्मा अर्थात आकाशादयः यथा सूक्ष्माः सन्ति तदपेक्ष्य परमात्मा तु इतोपि एतेषां सर्वेषां कारणं यदा उच्यते तदा एकैकस्य कारणदृष्ट्या पृथिव्याः कारणदृष्ट्या जलं सूक्ष्मं जलमिति कारणमस्ति पृथ्वी इति कार्यमस्ति कार्यकारणदृष्ट्या पृथिव्याः दृष्ट्या जलमिति एतद् यत् कारणं पृथिव्याः तज्जलं सूक्ष्मं जलमपि कार्यं भवति तदपेक्षया अग्निः सूक्ष्मः अग्निः कारणम् अग्निः अपि कार्यं भवति तस्य कारणं भवति वायुः सूक्ष्मः वायुः अपि कार्यमस्ति तस्य कारणं भवति आकाशः सूक्ष्मः। कार्यकारणदृष्ट्या यदा पश्यामः उत्तरोत्तरम् एकैकस्य विचारं कुर्मः चेत् आकाशः सर्वेषाम् अपेक्षया सूक्ष्मः। आकाशस्य अपि कारणं महत्तत्त्वस्य अपि कारणम् आकाशः तु भवतु आकाशः प्रकृतिः महत्तत्त्वं यदस्ति तस्यापि कारणं परमात्मा। तर्हि परमात्मा कियान् सूक्ष्मः इति उत्तरोत्तरं सूक्ष्मत्वं कथम् अतिसूक्ष्मत्वं ज्ञेयस्य। एवं उत्तरोत्तरं यथा एतेषां भूतभौतिकानां सूक्ष्मत्वम् उक्तं तथैव परमात्मनः तु इतोपि अतिसूक्ष्मत्वम् अस्ति तत्सूक्ष्मत्वं कथम् अस्ति ज्ञेयस्य इति उच्यते इति निर्दिश्यते इति तात्पर्यमस्ति। संगतिम् अनन्तरं पुनः पश्यामः आगामिनि पर्याये। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ।
प्रणाम स्वामी जी, धन्यवाद। धन्यवाद धन्यवाद स्वामी जी, प्रणाम। धन्यवाद स्वामी जी। धन्यवाद स्वामी जी। संस्कृत भाषायां स्वामी संस्कृतेन वदति चेत् प्रणाम स्वामीजी इति न भवति। प्रणमामि स्वामी जी। हाँ, प्रणमामि स्वामीजी, प्रणमामि स्वामिनः अथवा प्रणमामः, प्रणम्यते, अथवा प्रणामान् निवेदयामि इति तदा संस्कृतं भवति। अन्यथा प्रणमामि हाँ, प्रणमामि स्वामिनः। प्रणमामि स्वामिने। स्वामिन् इति एकवचने स्वामिन् संबोधने, बहुवचने स्वामिनः एकवचनमपि। प्रणमामि स्वामिन् अर्थात हे स्वामी जी, मैं आपको प्रणाम करता हूँ इति अर्थः भवति। भवन्तः सर्वे संस्कृत वेदांत श्रावकाः सन्ति खलु? प्रणमामि स्वामिन्। नारायण। धन्यवाद। तर्हि मिलामः। अस्तु। शुभदिनम्। ओम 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 ओम।